अथ श्री पृथ्वी गीता प्रारभ्यते। ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम भूम्यै नमः। प्रथमो अध्यायः मानव प्रश्नयोगः। मानव उवाच किं त्वं जीवनस्यात्रं किं धर्मो जगति तले कथं शान्तिम् अवाप्नोति ब्रूहि मे वसुधे शुभे त्वया धृतमिदं सर्वं पर्वताब्धे वनादिकं सर्वेषाम् आश्रयो भूत्वा कथं तिष्ठसि निर्भरा सुखदुःखे समायुक्तं संसारं परिवर्तनं पश्यामि चित्तविक्षेपात् तत्त्वं ज्ञातुमिहोत्सहे इति प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः पृथिवी तत्त्वो योगः। श्री पृथ्वी उवाच पंचभूतैः समायुक्तो देहोऽयं ते न संशयः मृत्तिका मे तनुर्भागः प्राणो वायुरुदाहृतः अग्निस्ते तेजसा युक्तो जलं भावप्रवर्तकम् आकाशः सर्वतो व्याप्तः आत्मा तत्र प्रकाशते नायं देहो न ते नाम न केवलं मनो ध्रुवम् शुद्ध चैतन्य रूपोऽसि ज्ञात्वैव मुच्यते भयात्। अथ तृतीयोऽध्यायः कर्मयोगे। मानव उवाच यदि सर्वं अनित्यं स्यात् कर्म किं नाम कारणं फलत्यागेन कथम् अत्र जीवनं सफलं भवेत्। पृथ्वी उवाच यथा बीजं ममाङ्के वे न चिन्तयति किंचन स्वधर्मं कुरुते नित्यं वृक्षत्वं लभते ध्रुवं तस्मात् कर्म समाचर त्वं त्यक्त्वा सर्वफलस्पृहां निष्काम भावयुक्तस्य मोक्षमार्गः प्रकाशते इति कर्मयोग नाम तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः समायोगः। मानव उवाच कथं समा मया कार्या दुःखपीडा समन्विते आहतस्य मनो नित्यं कथं शान्तिं निगच्छति। पृथ्वी उवाच मत्तले सर्वभूतानि चरन्ति स्थिरजङ्गमा नाहं द्वेषकर्म्येषां सर्वे मे तनया यथा समान दुर्बलत्वं हि महाशक्तिः परा स्मृता यया दुःखं विनिर्धूय प्रेमरूपा प्रवर्तते इति समायोग नाम चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः समत्वयोगः। श्री पृथ्वी उवाच नात्यर्थं संचयं कुर्यात् नात्यर्थं त्यागमाचरेत् मध्ये नैव प्रवर्तेत नदीव सागरं प्रति ऊर्ध्वं वृक्षो यथा याति मूलं भूमौ न मुञ्चति तथैव जीवनं कुर्यात् समत्वं योग उच्यते इति समत्वयोग नाम पंचमोऽध्यायः। अथ षष्ठोऽध्यायः प्रेमयोगः। मानव उवाच किं प्रेम कथ्यते मातः किं स्वरूपं सनातनं कथं हृदये प्रसादोऽयं जायते शान्तिदायकः। श्री पृथ्वी उवाच वर्षां गृह्णामि सन्तुष्टां सूर्यतापं तथैव च समभावेन यत् स्वीकृतं प्रेम तदिति कथ्यते करुणा यत्र तिष्ठन्ति स्वीकृतिश्च निरन्तरा भयं तत्र न विद्येत शान्तिरेव प्रजायते इति प्रेमयोग नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः धर्मयोगः। श्री पृथ्वी उवाच दानम् अन्नस्य धर्मो हि वृक्षाणां रोपणमेव च सत्यवाक्यं जलरक्षा सेवा भावश्च धार्मिकः येन भूतहितं नित्यं लोककल्याणकारकं स एव धर्म इत्युक्तो नान्यथा मनुसत्तमेः इति धर्मयोग नाम सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः आत्मज्ञानयोगः। मानव उवाच कोऽहं मातः कथं ज्ञेयं ब्रूहि मे ज्ञानमुत्तमम् येन संसारबन्धोऽयं शीघ्रं नश्यति निश्चितम्। श्री पृथ्वी उवाच यथा मृत्तिकया पुत्र घटरूप शतं भवेत् नाम भेदो भवेदत्र तत्त्वं तु एकमेव हि एवं सर्वेषु भूतेषु चैतन्यं परमं समम्
यः पश्यति स मुक्तात्मा ब्रह्मभावं स गच्छति इति आत्मज्ञानयोग नाम 8मो अध्यायः। अथ 9मो अध्यायः उपदेशयोगः। श्रीपृथिवी उवाच धैर्यं धारय नित्यं त्वं मूलं सस्यच्छ न विस्मर प्रेम कुरु जगत्यस्मिन् कृतज्ञो भव सर्वदा यत्र पतत्येव कालेन पुनरुत्थानमाप्नुयात् शुष्यत्यपि पुनर्हर्षात् हरित्वं प्रयाति इति उपदेशयोग नाम 9मो अध्यायः। अथ 10मो अध्यायः शरणागति योगः। मानव उवाच अंतकाले कुतो नाथः क्वहं सहायो भविष्यति कस्मिन् शान्त्यं समासाद्यं तिष्ठेयं निर्भयो नघ। श्रीपृथिवी उवाच ममाङ्के विश्रमे पुत्र दुःखकाले भयेषु च मत्तो जातोऽसि सर्वात्मन्मय्येव लयमेष्यसि मां भयसि सर्वदा पुत्र मया सार्धं भविष्यसि पूर्वचाप्याहमांसं ते पश्चादपि भविष्यति इति शरणागति योग नाम 10मो अध्यायः।